दशश्लोकी प्रकरणस्य द्वितीयं श्लोकं पठामः। न वर्णा न वर्णाश्रमाचारधर्माः न मेधारणाध्यानयोगादयोऽपि अनात्माश्रयाहं ममाध्यासहानात् तदेको वशिष्ठः शिवः केवलोऽहम्। अस्य श्लोकस्य सम्बन्धग्रन्थः अस्माभिः पूर्वस्मिन् पाठे दृष्टः। तत्र पूर्वपक्षी पृच्छति आत्मनो निर्धर्मकत्वे प्रमात्रादिव्यवहारस्य अध्यासमूलत्वेन ब्राह्मणो यजेत इत्येवमादीनां शास्त्राणाम् अप्रामाण्यप्रसङ्गः। यदि आत्मा निर्धर्मकः तर्हि प्रमात्रादिव्यवहाराः मिथ्या भवेयुः। तेषाम् अध्यासमूलत्वात्। एवं चेत् कर्मकाण्डस्य अप्रामाण्यं स्यात्। यदि कर्मकाण्डः अप्रमाणं तर्हि तस्यैव वेदस्य एकदेशभूतस्य वेदान्तस्याप्यप्रामाण्यं स्यात्। वेदाप्रामाण्ये तु कुतो ब्रह्मा सिद्धिरपि। यदि वेदान्तस्याप्यप्रामाण्यं तर्हि ब्रह्मणः सिद्धिरेव न भवेत्। ब्रह्मणः अस्तित्वम् एव न सिद्ध्येत। कुतः? तस्य तन्मात्रगम्यत्वात्। तस्य नाम ब्रह्मणः तन्मात्रगम्यत्वात् नाम शास्त्रमात्रगम्यत्वात् वेदमात्रगम्यत्वात्। कुतो वेदान्तमात्रगम्यत्वं ब्रह्मणः? शास्त्रयोनित्वादिति न्यायात्। शास्त्रयोनित्वात् इति ब्रह्मसूत्रे किञ्चिदधिकरणं वर्तते। तत्र ब्रह्मणः वेदान्तैकगम्यत्वं निश्चितं वर्तते। तस्मात् ब्रह्मणः विज्ञाने शास्त्रमेव प्रमाणम्। तस्य अन्यत् किमपि प्रमाणं नास्ति इत्येतत् सिद्धम्। तथा च वेदप्रामाण्यार्थं प्रमातृत्वादिव्यवहारस्य सत्यत्वम् अभ्युपेयम् इत्याशङ्क्य। तस्मात् ब्रह्मणः सिद्ध्यर्थं सिद्धान्तिना वेदान्तस्य प्रामाण्यं स्वीकार्यं भवति। यदि वेदान्तस्य प्रामाण्यं स्वीक्रियते तर्हि
कर्मकाण्डस्यापि प्रामाण्यं स्वीकार्यं भवति। यदि कर्मकाण्डं प्रमाणं तर्हि प्रमातृत्वादिव्यवहारस्य द्वैतस्य सर्वस्यापि प्रामाण्यं स्वीकार्यं भवति। आत्मनः कर्तृत्वस्य भोक्तृत्वस्य च प्रामाण्यं स्वीकार्यं भवति। एवं चेत् अद्वैतहानिः इति पूर्वपक्षस्य अभिप्रायः इत्याशङ्क्य इति आशंका पूर्वपक्षिणा प्रस्तुता वर्तते। तस्य उत्तरत्वेन सिद्धान्ती विकल्पयति किं तत्त्वज्ञानात् पूर्वम् अप्रामाण्यम् आपाद्यते ऊर्ध्वं वा इति। यत् पूर्वपक्षिणा प्रमात्रादिव्यवहारस्य न ब्राह्मणो यजेत इत्येवमादीनां शास्त्राणां नाम वेदस्य अप्रामाण्यं वेदान्तस्य अप्रामाण्यप्रसङ्गः इति यत् पूर्वपक्षिणा उक्तं तत् अप्रामाण्यं किं सम्यग्ज्ञानात् पूर्वं वा ऊर्ध्वं वा इति विकल्प्यते। किं तत्त्वज्ञानात् पूर्वम् अप्रामाण्यम् आपाद्यते, पूर्वपक्षिणा तत्त्वज्ञानात् पूर्वं शास्त्रस्य अप्रामाण्यमापाद्यते इति एकः पक्षः। ऊर्ध्वं वा अथवा तत्त्वज्ञानात् ऊर्ध्वं तत्त्वज्ञानात् पश्चात् अप्रामाण्यमापाद्यते वा इति अपरः पक्षः। तत्र आद्ये सर्वेषां प्रमाणानाम् अविद्यावद्विषयत्वेन तादृशायां तद्दशायां बाधाभावात् निष्प्रत्योहं प्रामाण्यम्। तत्र आद्ये इत्युक्ते तत्त्वज्ञानात् पूर्वम् अप्रामाण्यम् आपाद्यते चेत् तथा तु अस्माभिः नोच्यते। तादृशः दोषः अस्माकं नास्ति एव। कुतः? सर्वेषां प्रमाणानाम् अविद्यावद्विषयत्वेन सर्वाणि प्रमाणानि अविद्यावद्विषयाणि भवन्ति। अविद्यावतः नाम अविदुषः एव अज्ञानिनः एव प्रमाणप्रमेयव्यवहारो भवति, न तु विदुषः। तस्मात् सर्वेषां प्रमाणानाम् अविद्यावद्विषयत्वेन तद्दशायां नाम अविद्यादशायां तत्त्वज्ञानात् पूर्वं बाधाभावात् तत्र द्वैतस्य प्रमात्रादिव्यवहारस्य बाधः न भवति। यावत्पर्यन्तं प्रमात्रादिव्यवहारस्य बाधो न भवति तावत्पर्यन्तं शास्त्राणां प्रामाण्यं निष्प्रत्योहं तिष्ठति, नाम निर्विघ्नं तिष्ठति इत्यभिप्रायः। तत्त्वज्ञानात् पूर्वं शास्त्राणां प्रामाण्ये कोऽपि बाधः नास्ति। तस्मात् पूर्वपक्षिणा ब्रह्मज्ञानात् पूर्वं शास्त्राणाम् अप्रामाण्यप्रसङ्गः आपादयितुं न शक्यते इति तत्र कोऽपि दोषः नास्ति।
तत्त्वज्ञानात् पूर्वम् अप्रामाण्य प्रसंगः नास्ति। तस्मात् प्रथमः विकल्पः पूर्वपक्षिणा आपाद्यते चेत् तत्र अस्माकं तादृशः दोषः नास्ति। द्वितीये तु इष्टापत्तेः इष्टापत्तिरेव। यदि पूर्वपक्षिणा द्वितीयः विकल्पः उच्यते, प्रथमो विकल्पः निरस्तः, द्वितीयः विकल्पः पूर्वपक्षिणा उच्यते, तत्त्वज्ञानात् ऊर्ध्वं शास्त्राणाम् अप्रामाण्य प्रसंगः इति, तदा वयं वदामः एवं चेत् इष्टापत्तिः नाम अस्माकम् इदम् इष्टमेव इति। यदि तत्त्वज्ञानात् ऊर्ध्वम् अप्रामाण्यं भवति इति पूर्वपक्षिणा उच्यते तर्हि तदस्मदिष्टमेव। इत्याह। तदिष्टमेव इत्येतत् अनेन श्लोकेन उच्यते। न वर्णानवर्णाश्रमाचारधर्माः न मे धारणाध्यानयोगादयोऽपि अनात्माश्रयाहं ममाध्यासहानात् तदेकोऽवशिष्टः शिवः केवलोऽहम्। अत्र न मे धारणाध्यानयोगादयोऽपि इतीयं पंक्तिः आदौ पठनीया। न मे धारणाध्यानयोगादयः अपि सन्ति। हाँ, क्षणं क्षणं। धारणा ध्यानं योगः, धारणा च ध्यानं च योगः च। धारणाध्यानयोगाः धारणाध्यानयोगाः आदयः येषां ते धारणाध्यानयोगादयः इति बहुव्रीहि समासः। अष्टांगयोगस्य त्रीणि अंगानि अत्र उक्तानि भवन्ति। अष्टांगयोगे अष्टौ अंगानि सन्ति। यमः, नियमः, आसनं, प्राणायामः, प्रत्याहारः, धारणा, ध्यानं, समाधिः इति। अत्र समाधिः इति अंगम् एव अत्र योगः इति शब्देन उक्तः। धारणाध्यानयोगादयः मम न सन्ति। अत्र धारणादिभिः सर्वाण्यपि शास्त्रोक्तानि साधनानि ग्रहीतुं शक्यन्ते। सर्वाण्यपि शास्त्रोक्तानि साधनानि वस्तुगत्या मम न सन्ति। अहं तेषां कर्ता न भवामि। तानि मम कर्तव्यानि न भवन्ति इत्यभिप्रायः। कुतो न कर्तव्यानि भवन्ति इत्युक्ते तत्र हेतुत्वेन प्रथमं पादं पठनीयम्। न वर्णानवर्णाश्रमाश्चारधर्माः
इति द्वितीयस्य पादस्य हेतुत्वेन प्रथमं पादं सम्बध्यते। न वर्णाः मम वर्णाः न सन्ति, ब्राह्मणादयो वर्णाः मम न सन्ति। यदि वर्णाः न सन्ति तर्हि वर्णाश्रमाचारधर्माः अपि मे न सन्ति। अत्र वर्णाः च आश्रमाश्च वर्णाश्रमाः इति द्वन्द्वसमासः। आचाराः च धर्माः च आचारधर्माः इति अपरः द्वन्द्वसमासः। द्वन्द्वयोः द्वयोर्मध्ये षष्ठी तत्पुरुषसमासो भवति। वर्णाश्रमाणाम् आचारधर्माः वर्णाश्रमाचारधर्माः इत्युक्ते वर्णानाम् आचाराः धर्माश्च आश्रमाणाम् आचाराः धर्माश्च इत्यभिप्रायः। वर्णसम्बद्धाः केचन आचाराः सन्ति। स्नानादयः ब्राह्मणेन एतावत् कृत्वा स्नानम् अनुष्ठेयम्, द्विहि वा त्रिहि वा ब्राह्मणेन स्नानम् अनुष्ठेयम्। एवं प्रत्येकस्य वर्णस्य स्नानादीनां नियमः अस्ति। अयमेव वर्णसम्बद्धः आचारः इत्युच्यते। तथैव आश्रमसम्बद्धोऽपि आचारः वर्तते। सन्यासिना एतावन्ति स्नानान्यनुष्ठेयानि प्रत्यहम्, गृहस्थेन एतावन्ति स्नानान्यनुष्ठेयानि, ब्राह्मणेन सन्यासिना एतावत् भोजनं करणीयम्, अष्टौ ग्रासा मुनेर्भक्ष्याः इत्युच्यते। मुनेः नाम सन्यासिनः अष्टौ ग्रासाः भक्ष्या भवन्ति। षोडशः अरण्यवासिनः, अरण्यवासी नाम वानप्रस्थः, तेन षोडशग्रासाः भोक्तव्याः। 32 गृहस्थस्य, गृहस्थेन 32 ग्रासाः भोक्तुं शक्यन्ते। यथेष्टं ब्रह्मचारिणाम्, ब्रह्मचारिणा तु यथेष्टं भोक्तुं शक्यते इति आश्रमसम्बद्धाः आचाराः सन्ति। केन कियत् भोजनम् अनुष्ठेयम् तत्रापि आश्रमानुसारेण नियमो वर्तते। सर्वैः एकरूपेण भोक्तुं न शक्यते। एवं आचारधर्माः सन्ति, आश्रमाणाम् आचाराः सन्ति, वर्णानाम् आचाराः सन्ति, आश्रमाणाम् अपि आचाराः सन्ति। तथैव वर्णानां धर्माः सन्ति। प्रत्येकस्य वर्णस्य धर्मः भिन्नः वर्तते। यथा ब्राह्मणस्य धर्मः कः, यजनं याजनं दानं परिग्रहः अध्ययनम् अध्यापनम् इत्येतानि इत्येते षट् धर्माः ब्राह्मणस्य सन्ति इत्युच्यते। क्षत्रियस्य अपि वर्णधर्माः सन्ति।
शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनम् इत्यादयः धर्माः सन्ति। एवं प्रत्येकस्य वर्णस्य धर्मः वर्तते। ते एव अत्र उच्यन्ते वर्णाश्रमाचारधर्माः इति। यदि वर्णाः न सन्ति तर्हि वर्णसम्बद्धाः आश्रमाः वा आचाराः वा धर्माः वा अपि न सन्ति। एवं चेत् विहितानां साधनानाम् अनुष्ठानम् अपि मोक्षार्थं यानि साधनानि अनुष्ठेयानि तानि अपि मम न सन्ति इत्यभिप्रायः। अत्र वर्णाः इत्यत्र हेतुत्वेन तृतीयं पादं सम्बध्यते। कुतो वर्णाः न सन्ति? अनात्माश्रयाहं ममाध्यासहानात् इति तृतीयः पादः प्रथमस्य पादस्य हेतुत्वेन सम्बध्यते। अनात्मा आश्रयः यस्य सः अनात्माश्रयः। अनात्माश्रयः च असौ अहं ममाध्यासः। अनात्माश्रयाहं ममाध्यासः तस्य हानम् अनात्माश्रयाहं ममाध्यासहानम्। तस्मात् अनात्माश्रयाहं ममाध्यासहानात् इति समासः। अत्र अनात्मशब्देन अविद्या विवक्षिता भवति। अविद्या एव आश्रयः। आश्रयः इत्युक्ते कारणम् इत्यभिप्रायः। अत्र आश्रयशब्देन कारणं विवक्षितम्। अविद्या एव अनात्मभूता अविद्या एव अहं मम इति अध्यासानां कारणं भवति। तस्मात् अहं मम अध्यासः अनात्माश्रयः इत्युक्तः। अनात्मा इत्युक्ते अविद्या। अविद्या आश्रयः कारणं यस्य सः अनात्माश्रयः। तादृशः अहं ममाध्यासः। तस्य हानात् ज्ञानेन तस्य हानं भवति, तस्य निवृत्तिर्भवति। यदा अध्यासः निवृत्तः ज्ञानेन आदौ अज्ञानं निवर्तते। यदा अज्ञानं निवृत्तं तदा देहेन्द्रियादिषु अहं मम इति अभिमानरूपः यो अध्यासो वर्तते सोऽपि निवृत्तो भवति। अज्ञाननिवृत्त्या देहेन्द्रियादिषु अहं मम इति अध्यासस्य निवृत्तिर्भवति। यदा अध्यासः निवृत्तो भवति तदा वर्णाश्रमादीनामपि निवृत्तिर्भवति। कुतः? देहस्य एव वर्णादयः सन्ति, न तु आत्मनः। वर्णः आश्रमः वा देहस्य धर्मः।
न तु आत्मनो धर्मः। तस्मात् यावत्पर्यन्तं देहादिषु अध्यासरूपः अभिमानः तिष्ठति तावत्पर्यन्तम् अस्माकं वर्णादयः सन्ति। अहं ब्राह्मणः, अहं गृहस्थः, अहं सन्यासी इत्यस्माभिर्वक्तुं शक्यते। किन्तु यदा देहेन्द्रियादिषु अभिमानं निवृत्तं, देहेन्द्रियादिषु अभिमानः यदा निवृत्तो भवति, निवृत्ते अभिमाने वर्णादयः अपि निवृत्ताः भवन्ति। यदा वर्णादयो निवृत्ताः तदा वर्णसम्बद्धाः आचाराः धर्माश्च निवृत्ता भवन्ति। यदा वर्णसम्बद्धाः आचाराः धर्माश्च निवृत्ता भवन्ति तदा शास्त्रोपदिष्टानि ध्यानादीनि साधनान्यपि निवृत्तानि भवन्ति। एवं तदेकोऽवशिष्टः शिवः केवलोऽहम्। यदा एतत् सर्वं निवृत्तं, सर्वमपि मिथ्या, तदा किम् अवशिष्यते? एकः अवशिष्टः शिवः, आत्मा सच्चिदानन्दरूपः आत्मा एक एवावशिष्यते, सः अहमस्मि। इदानीं श्लोकस्य व्याख्यानं पठामः। वर्णाः ब्राह्मणत्वादयः। वर्णाः, वर्णशब्दस्य अनेके अर्थाः सन्ति। वर्णशब्दस्य रूपम् इत्यप्यर्थो वर्तते। वर्णः इत्युक्ते रूपं, रक्तादिकं रूपं। किन्तु अत्र सः अर्थः न अभिप्रेतः। तस्मात् व्याख्याता वदति अत्र वर्णाः इत्युक्ते ब्राह्मणत्वादयो वर्णाः स्वीकार्याः। ब्राह्मणः, क्षत्रियः, ब्राह्मणत्वम् इति वर्णः। ब्राह्मणत्वम् इति वर्णः यस्य वर्तते सः ब्राह्मणः इत्युच्यते। वस्तुगत्या ब्राह्मणः इति वर्णः, ब्राह्मणत्वं वर्णः। यस्य ब्राह्मणत्वं वर्तते सः ब्राह्मणः। एवं भेदो वर्तते। ब्राह्मणः इत्युक्ते व्यक्तिः भवति, तस्य वर्णः ब्राह्मणत्वम् इति। तस्मात् ब्राह्मणत्वादयः वर्णाः इत्युक्तम्, न तु ब्राह्मणादयः वर्णाः इति। आश्रमाः ब्रह्मचर्यादयः। ब्रह्मचर्यादयः आश्रमाः। ब्रह्मचर्यं, गार्हस्थ्यं, वानप्रस्थः, सन्यासः इति चत्वारः आश्रमाः सन्ति। ब्रह्मचारी, गृहस्थः इति तु आश्रमिणः नाम। यदा आश्रमः पृच्छ्यते तदा ब्रह्मचर्यम् इति वक्तव्यम्, गार्हस्थ्यम् इति वक्तव्यम्।
किंतु यदा आश्रमी पृच्छते तदा ब्रह्मचारी गृहस्थः इति वक्तव्यम्। आचाराः स्नानशौचादयः, अत्र आचाराः इति पृथग् उक्तं, धर्मः इति पृथग् उक्तं। प्रायः धर्मः इति शब्देन एव आचाराः अपि ग्रहीतुं शक्यन्ते, किन्तु अत्र आचाराः पृथग् उक्ताः सन्ति। के आचाराः? स्नानशौचादयः, स्नानम्, अन्यानि अपि शौचनियमानि, अन्ये अपि शौचनियमाः आचारपदेन ग्रहीतुं शक्यन्ते। शौचनियमाः, भोजननियमाः अपि प्रायः एते शिष्टानां व्यवहारं दृष्ट्वा ज्ञायन्ते, तस्मादेते आचाराः इत्युच्यन्ते। यथा धर्मस्य प्रमाणानि कानि इत्यत्र उच्यते, वेदः स्मृतिः सदाचारः इति। तत्र बहवो धर्माः, बहवः अनुष्ठेयविषयाः अस्माभिः शिष्टेभ्यः ज्ञायन्ते। शिष्टान् दृष्ट्वा तैः यत् धर्मबुद्ध्या अनुष्ठीयते तत् अनुष्ठेयम् इति अस्माभिः ज्ञायते। तान् दृष्ट्वा वयं तादृशम् अनुष्ठेयम् अनुतिष्ठामः। प्रायः ते एव आचाराः इत्युच्यन्ते। यथा पुत्रः स्वं पितरं दृष्ट्वा अवगच्छति, मया 2 स्नातव्यं, 3 स्नातव्यम्, एवं पुत्रः पितरं दृष्ट्वा अवगच्छति। प्रायः आचाराः एवं भवन्ति। यत् वयं सत्पुरुषान् वा शिष्टान् वा दृष्ट्वा अनुतिष्ठामः ते आचाराः इत्युच्यन्ते। किन्तु यत् शास्त्रेण अवगत्य अनुतिष्ठामः ते धर्माः उच्यन्ते। धर्माः ब्रह्मचर्य गुरुसेवादयः, ब्रह्मचर्यं ब्रह्मचारिणः धर्मः ब्रह्मचर्यं, गुरुसेवा गुरोः सेवा, एते सर्वेपि धर्माः भवन्ति। ये श्रुतौ वा श्रुतिषु वा स्मृतिषु वा उपदिष्टाः ते धर्माः इत्युच्यन्ते। ये श्रुतिषु वा स्मृतिषु वा साक्षात् नोपदिष्टाः किन्तु सत्पुरुषान् दृष्ट्वा अवगच्छामः ते आचाराः इति उच्यन्ते इति आचारस्य धर्मस्य च भेदः एवं कर्तुं शक्यते। अत्र द्वन्द्वद्वयगर्भषष्ठी तत्पुरुषेण वर्णानाम् आचारधर्माश्च आश्रमाणाम् अपि आचारधर्माश्च लभ्यन्ते। अत्र द्वन्द्वद्वयगर्भषष्ठी तत्पुरुषेण आदौ द्वन्द्वद्वयं करणीयम्। प्रथमः द्वन्द्वः वर्णाः च आश्रमाः च इति एकः द्वन्द्वः। अपरः द्वन्द्वः आचाराः च धर्माश्च इति आचारधर्माः इति अपरः द्वन्द्वः।
एवं द्वन्द्वद्वय गर्भषष्ठी तत्पुरुषे नाम प्रथमस्य द्वन्द्वस्य द्वितीयेन द्वन्द्वेन सह समासो भवति। षष्ठी तत्पुरुष समासः वर्णाश्रमाणाम् आचारधर्माः इति। एवं क्रियते चेत् वर्णानाम् आचारधर्माश्च आश्रमाणाम् अपि आचारधर्माश्च लभ्यन्ते। वर्णानाम् आश्रमधर्माः आचारधर्माः नाम वर्णानाम् आचाराः वर्णानां धर्माः, आश्रमाणाम् अपि आचाराः धर्माश्च इति लभ्यन्ते, सर्वेपि लभ्यन्ते। यदि अस्माभिः द्वन्द्वसमासः एव क्रियते, वर्णाः च आश्रमाः च आचाराः च धर्माः च इति, तदा अयमर्थः न लभ्यते इत्यभिप्रायः। धारणा ब्रह्मणि बाह्यविषयत्यागेन मनसः स्थैर्यम्। इदानीं धारणादीनाम् अर्थः प्रदर्श्यते। धारणा इत्युक्ते ध्यानात् पूर्वं यत् अंगं वर्तते सा धारणा इत्युच्यते। ब्रह्मणि बाह्यविषयत्यागेन ब्रह्मणि मनसः स्थैर्यम् नाम ब्रह्मणि मनसः स्थापनं, ध्येये विषये मनसः स्थापनं धारणा इत्युच्यते। देशबन्धश्चित्तस्य धारणा इति योगसूत्रम्। ध्यानं परमात्मचिन्तनं। ध्यानम् इत्युक्ते परमात्मचिन्तनं नाम आदौ धारणा अवस्थायां प्रायः मनः कञ्चित् कालं विषये तिष्ठति, विच्छिद्य तिष्ठति। यदा विच्छिद्य तिष्ठति तदा धारणा इत्युच्यते। किन्तु ध्यानम् इत्युक्ते तत्र प्रयत्नो वर्तते, किन्तु प्रयत्नेन अविच्छिन्नं सत् यदा मनः ध्येये विषये तिष्ठति तदा ध्यानम् इत्युच्यते। ध्यानं परमात्मचिन्तनं नाम अविच्छिन्नं सत् विजातीयप्रत्ययेन अनन्तरितं सत् मनः यदा परमात्मनि तिष्ठति, यत्नपूर्वकं तिष्ठति, तदा ध्यानम् इत्युच्यते। योगः चित्तवृत्तिनिरोधः। योगः इत्युक्ते चित्तवृत्तिनिरोधः नाम अयत्नपूर्वकं, यत्नं विना एव मनः विषये तिष्ठति, ध्येये विषये तिष्ठति इति चेत् योगः इति वक्तुं शक्यते। आदिशब्देन श्रवणमननादयो गृह्यन्ते। आदिशब्देन अन्यानि अपि सर्वाणि साधनानि गृह्यन्ते। श्रवणं मननं सर्वं। सर्वेषां ज्ञानोत्तरकाले असत्त्वे हेतुमाः। एतत् सर्वं कदा नास्ति? ज्ञानात् पूर्वम् अस्ति। ज्ञानात् पूर्वमेव नास्ति इति चिन्त्यते चेत् तत्र कष्टं वर्तते। ध्यानात् ऊर्ध्वमेव न, ज्ञानोत्तरकाले एव एतेषां सर्वेषाम् असत्त्वमुच्यते। ज्ञानोत्तरकाले सर्वेषाम् असत्त्वे हेतुमाः। अनात्माश्रयाहं ममाध्यासहानात् इति। अनात्मा, आत्मविरोधिनी अनात्मा। प्रायः
यदा वयम् अनात्मा इति वदामः तदा तत्र नञर्थः भिन्नः इत्यस्ति। अन्यार्थे नञ् स्वीक्रियते। अनात्मा इत्युक्ते किम्? आत्मनः अन्यः अनात्मा इति अन्यार्थे नञ् प्रायः स्वीक्रियते। किन्तु अत्र नञ् अन्यार्थे नास्ति। अत्र नञ् विरोधार्थे वर्तते। अनात्मा इत्युक्ते आत्मविरोधिनी इत्यर्थः। आत्मविरोधिनी इत्युक्ते आत्मज्ञानविरोधिनी इत्यभिप्रायः। आत्मज्ञानविरोधिनी इत्यभिप्रायः। वस्तुगत्या अविद्या आत्मविरोधिनी न भवति। कुतः? आत्मा अस्ति चेदपि तत्र अविद्या वर्तते। तस्मात् अविद्या आत्मविरोधिनी इति वक्तुं न शक्यते। तस्मादत्र आत्मविरोधिनी इत्यनेन आत्मज्ञानविरोधिनी इत्यभिप्रायः। आत्मज्ञानं तु अविद्याविरोधी भवति। यदा आत्मज्ञानम् उत्पद्यते तदा अविद्या नश्यति। उत्पन्ने ज्ञाने अविद्या नष्टा भवति। तस्मात् आत्मज्ञानविरोधिनी इत्यभिप्रायः। अविद्या तदाश्रयः नाम तदुपादानः। तदाश्रयः इत्युक्ते तदुपादानः। तत् न सा उपादानं यस्य सः तदुपादानः। सा उपादानं यस्य सः तदुपादानः इति बहुव्रीहि समासः। अविद्या उपादानं, सा इत्युक्ते अविद्या। अविद्या उपादानं यस्य सः नाम यस्य अविद्या कारणं भवति सः। कः सः? अहंकार ममकारादि अध्यासः। अहंकार अध्यासः ममकाराध्यासः नाम अहम् इति अध्यासः। देहेन्द्रियादिषु अहम् इति अध्यासः। बाह्येषु विषयेषु पुत्रदारादिषु मम इति अध्यासः। अहम् एषः मम एते इति अध्यासः। तस्य मूलस्य अपि अध्यासः, तस्य मूलस्य तस्य अध्यासस्य अध्यासः अयम् अध्यासः मूलं भवति। कस्य मूलं? वर्णाश्रमादीनां मूलं भवति। मूलस्यापि नाम वर्णाश्रमादीनां मूलस्य अध्यासस्य अपि तत्त्वज्ञानेन हानात्। तत्त्वज्ञानेन आत्मज्ञानेन तस्य हानं भवति, निवृत्तिर्भवति। तस्मात् तत्प्रयुक्त वर्णाश्रमादिव्यवहारो नास्ति इत्यर्थः। तत्प्रयुक्त नाम अध्यास प्रयुक्त वर्णाश्रमादिव्यवहारः नास्ति, ज्ञानादूर्ध्वं नास्ति। तस्मात् ज्ञानादूर्ध्वं शास्त्रस्य अप्रामाण्यम् अस्माकम् इष्टमेव इति यदि पूर्वपक्षी
शास्त्रस्य अप्रामाण्यम् आपादयति तदा यदि ज्ञानादूर्ध्वमप्रामाण्यमुच्यते चेत् अस्माकम् इष्टमेव तत्र नास्ति कोऽपि दोषः इति समाहितं पूर्वपक्षिणः आशंका समाहिता भवति। इदानीं द्वितीयः श्लोकः समाप्तः। इदानीं तृतीयस्य श्लोकस्य सम्बन्धः वर्णाश्रमादिव्यवहारस्य मिथ्याज्ञानमूलत्वेन मिथ्यात्वं दृढयितुं तद्व्यतिरेके सुषुप्तौ तद्व्यतिरेकमाह। वर्णाश्रमादिव्यवहारस्य मिथ्याज्ञानमूलत्वेन मिथ्यात्वं दृढयितुं वर्णाश्रमादिव्यवहारस्य मिथ्यात्वं दृढयितुं वर्णाश्रमादिव्यवहारः मिथ्या इत्येतत् पूर्वमेव उक्तं, किन्तु तस्य इतोपि किञ्चित् दार्ढ्यम् अपेक्षितम्। पूर्वं ज्ञातं चेदपि तत्र निश्चयदार्ढ्यम् अपेक्षितम्। तदेव सम्पादयितुं तस्य मिथ्यात्वम् उच्यते। कथं मिथ्यात्वं? मिथ्याज्ञानमूलत्वेन मिथ्यात्वम्। मिथ्याज्ञानमूलत्वेन अत्र मिथ्याज्ञानम् इत्युक्ते मिथ्या च तज्ज्ञानं च मिथ्या च तज्ज्ञानं मिथ्याज्ञानम् इति कर्मधारयसमासः, न तु मिथ्या च तद् अज्ञानं मिथ्याज्ञानम् इति। वस्तुगत्या अन्यत्र यदा अध्यासभाष्यम् अस्माभिर्दृष्टं तदा तत्र मिथ्याज्ञानम् इत्यस्य अर्थं व्याख्याता वदति। विवरणकारः पञ्चपादिकाकारः वदति मिथ्या च तत् अज्ञानं मिथ्याज्ञानम् इति। किन्तु अत्र मिथ्याज्ञानम् इत्यस्य अर्थः मिथ्या च तत् ज्ञानं मिथ्याज्ञानम्। मिथ्याज्ञानम् इत्युक्ते भ्रमात्मकं ज्ञानम् इत्यर्थः। भ्रमात्मकं ज्ञानम् इत्युक्ते अध्यासः। अध्यासमूलत्वात् वर्णाश्रमादिव्यवहारस्य मिथ्यात्वम्। वर्णाश्रमादिव्यवहारस्य मिथ्याज्ञानमूलत्वेन नाम अध्यासमूलत्वेन मिथ्यात्वं दृढयितुम् तद्व्यतिरेके सुषुप्तौ तद्व्यतिरेकम् आह। सुषुप्तौ तद्व्यतिरेके नाम मिथ्याज्ञानव्यतिरेके। सुषुप्तौ मिथ्याज्ञानं नास्ति नाम अध्यासः नास्ति। देहेन्द्रियादिना सह अहम् इति अध्यासः नास्ति। बाह्यैः विषयैः सह मम इति अध्यासोऽपि नास्ति। तस्मात् सुषुप्तौ अध्यासव्यतिरेके नाम अध्यासस्य अभावे तद्व्यतिरेकं नाम वर्णाश्रमादिव्यवहारस्य व्यतिरेकम् आह। वर्णाश्रमादिव्यवहारस्य अपि सुषुप्तौ अभावः दृश्यते। नाम यदा अध्यासः अस्ति तदा वर्णादिव्यवहारः। अध्याससत्त्वे वर्णाश्रमादिव्यवहारसत्त्वम् इति अन्वयः। अध्यास अभावे वर्णाश्रमादिव्यवहाराभावः।
अभावः। जाग्रदवस्थायाम् उभयोः अन्वयः दृश्यते। जाग्रदवस्थायाम् अध्यासः अस्ति, वर्णाश्रमादिव्यवहारः अस्ति इति उभयोः अन्वयः। सुषुप्त्यवस्थायाम् अध्यासः नास्ति, वर्णाश्रमादिव्यवहारः अपि नास्ति। अध्यास अभावे वर्णाश्रमादिव्यवहार अभावः इति व्यतिरेकः। अत्र व्यतिरेकः उच्यते। सुषुप्तौ अध्यासव्यतिरेकपूर्वकः वर्णाश्रमादिव्यवहारव्यतिरेकः उच्यते। श्लोकं पठामः। न माता पिता वा न देवा न लोकाः न वेदा न यज्ञा न तीर्थं ब्रुवन्ति सुषुप्तौ निरस्तातिशून्यात्मकत्वात् तदेको वशिष्ठश्चिवः केवलोऽहम्। सुषुप्तौ, सुषुप्तौ इति पदम् आदौ स्वीकार्यम्। सुषुप्तौ माता, माता न अस्ति, मे माता न अस्ति, मम माता न अस्ति। मम माता इति न ब्रुवन्ति, मम माता इति न ब्रुवन्ति। सुषुप्तौ मम माता इति जनाः न ब्रुवन्ति। नाम मातुः सह मम इति अभिमानम्, अभिमानरूपं रूपः अध्यासः सुषुप्तौ न दृश्यते। सम्बन्धरूपः अध्यासः सुषुप्तौ न दृश्यते। पिता इति न ब्रुवन्ति, देवाः इति न ब्रुवन्ति, लोकाः इति न ब्रुवन्ति, वेदाः इति न ब्रुवन्ति, यज्ञाः इति न ब्रुवन्ति, तीर्थम् इति न ब्रुवन्ति। सुषुप्तौ मे माताः, माता पिता देवाः लोकाः वेदाः यज्ञाः तीर्थम् इति न ब्रुवन्ति। नाम सुषुप्तौ केनचिदपि सह अभिमानं न दृश्यते इत्यभिप्रायः। नाम अध्यासः न दृश्यते। अपि च अध्यासपूर्वकः व्यवहारोऽपि न दृश्यते। अध्यासः न दृश्यते, अध्यासपूर्वकः व्यवहारोऽपि न दृश्यते इत्यभिप्रायः। एवं चेत् सुषुप्तौ किमपि नास्ति, न अध्यासः अस्ति, न अध्यासपूर्वको व्यवहारोऽपि वर्तते
इति चेत् सुषुप्तौ तु शून्यं स्यात्। किमपि नास्ति चेत् तत्र शून्यं स्यादिति कस्यचिदाशङ्का भवेत्। तन्निरासार्थमुच्यते निरस्तातिशून्यात्मकत्वात्। तत्र अतिशून्यात्मकत्वं नास्ति। कुतः नास्ति इति चेत् तत्र सुषुप्तेः साक्षी वर्तते। सुषुप्तेः साक्षिभूतः आत्मा सुषुप्तौ अपि अस्ति। तस्मात् यद्यपि तत्र विषयाः न सन्ति, यद्यपि तत्र व्यवहारो न दृश्यते, तथापि तत्र अतिशून्यात्मकत्वं नास्ति। आत्मनः तत्रापि विद्यमानत्वात् निरस्त अतिशून्यात्मकत्वात्। तस्मात् तदेकः अवशिष्टः। तत्र सुषुप्तौ एकः अवशिष्टः आत्मा एकः अवशिष्टो भवति। तादृशः शिवः केवलः, केवलः शिवः अहम् अस्मि। अस्य व्याख्यानम् अग्रिमे पाठे पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः।